अहम् अद्य भवतां पुरतः एकां कथां वदामि। मम कथयाः नाम नष्टमनोरथः। नष्टमनोरथः एकस्मिन् ग्रामे कश्चन दरिद्रः वसति। एकदस पात्रपूर्णं लाजचूर्णं प्राप्नोति। स लाजचूर्णं शयनगृहे पादसमीपे संस्थाप्य शेदे। दिवासुन्नि एवं चिन्तयति, लाजचूर्णा विक्रिया अहं धनं सम्पादयामि। तेनाधनेन अजं क्रीणामि। कालक्रमेण अजसमूहः भवति। तान् विक्रिय धनं सम्पादयामि। कालान्तरे धेनूनां समूहः सम्भवति। धेनूविक्रिय अश्वं स्वीकरोमि। कालान्तरे अश्वानां समूहः सिद्ध्यति। तेषां विक्रियेण अहं महाधनिकः भवामि। बृहद्गृहं निर्मीय प्रभुकुमारीं परिणयामि। एक पुत्र जायते। आयव्ययगणना समये पुत्रः रोदिति। पुत्रस्य रोदनं श्रुत्वा झटिति उत्तिष्ठति। पादाघातेन समीपे स्थापितः लाजपूर्णः कलशः भग्नः अभवत्। धन्यवादः।